भवते समुश्रेजा अन्भवति जाजमानः अन्धेरा सख्यपदमुन्नजन्ति साधिनो मनसा देवन्दः साङ्गागसाजुधान समाहनाय सपरिवाराय सर्वालङ्कारभूषिताय आपदुद्धारणोटुकभैरवाय नमः दिव्यमङ्गलवस्त्रं समर्पयामि नमः स्वाहा याः फलिनीर्या अफला पुष्पायाश्च पुष्पिनीः बृहस्पतिप्रसूतास्तानो मुञ्चन्द्वगुं सह पुष्पमालिकां समर्पयामि नमः स्वाहा ॐ क्षेत्रस्य पतिना भजगं हृदयने भजजामसि रामस्वं मोढजित्वासनो मृढातीदृशे मधुमाता ऋता जते मधुक्षरन्ति सिन्धवः महावीर्नः सम्पोषधीः मधुनग्नमुतोषधि मधुमत्पार्थिवसूरजः मधुर्योरस्तुरस्थिता मधुमागमस्तु सूरजः मास्मीर्गावो भवन्तु नः मधु अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणी अमृतं श्रावज श्रावज स्वाहामृतं भवतु अवस्थात्रजानाम् एकीकरणं स्थूलं यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तमेधिर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षां वरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोदितं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति साङ्गाय साजुधाय समाहनाय परिवाराय सर्वालङ्कारभूषिताय सर्वाभीष्टप्रदायकाय कर्णाकर्षणभैरवस्वरूपाय आपदुद्धारणोटुकभैरवाय नमः गन्धपुष्पाक्षरकुङ्कुमफलताम्बूलसहिता महापूर्णाहुतिं समर्पयामि नमः स्वाहा